हरिः ओम्। नमः सर्वेभ्यः। रघुवंशस्य 12 सर्गस्य अद्य 13 पाठः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। प्रारम्भे 10 श्लोकान् पठामः। सावक्रनखधारिण्या वेणुकर्कशपर्वया अङ्कुशाङ्कारयाङ्गुल्या तावतर्जयदम्बरे प्राप्य चाशुजनस्थानं खरादिभ्यस्तथाविधम् रामोपक्रममाचख्यौ रक्षः परिभवं नवम् मुखावयवलूनां तां नैरृता यत्पुरोदधुः रामाभियायिनां तेषां तदेवाभूतमङ्गलम् उदायुधानापततस्तान् दृक्तान् प्रेक्ष्य राघवः निदधे विजयाशंसां चापे सीतां च लक्ष्मणे एको दाशरथिः कामं यातुधानाः सहस्रशः ते तु यावन्त एवाजौ तावांश्च ददृशे सतैः असज्जनेन काकुत्स्थः प्रयुक्तम् अथ दूषणम् न चक्षमे शुभाचारः स दूषणमिवात्मनः तं शरैः प्रतिजग्राह खरत्रीशिरसौ च सः क्रमशस्ते पुनस्तस्य चापात् सममिवोद्ययुः तैस्त्रयाणां शितैर्बाणैर्यथा पूर्वविशुद्धिभिः आयुर्देहातिगैः पीतं रुधिरं तु पतत्रिभिः तस्मिन् रामशरोत्कृत्ते बले महति रक्षसाम् उत्थितं ददृशेऽन्यच्च कबन्धेभ्यो न किञ्चन सा बाणवर्षिणं रामं योधयित्वा सुरद्विषाम् अप्रबोधाय सुष्वाप गृध्रच्छायेव रूथिनी। एतेभ्यः श्लोकेभ्यः 41तमः श्लोकः अस्माभिः पूर्वस्मिन् वर्गे पठितः। सा वक्रनखधारिण्या वेणुकर्कशपर्वया अङ्कुशाकारयाङ्गुल्या तौ अतर्जयत् अम्बरे। शूर्पणखायाः कर्णः नासिका च कृत्ता तदनन्तरं स्वयमपि भीता शूर्पणखा क्रुद्धा च जाता रामं लक्ष्मणं च अतर्जयत् इत्युक्ते तर्जयन्ती स्वस्थानं प्रति निर्गतवती इति अस्य श्लोकस्य आशयः आसीत्। इदानीं स्वस्थानं प्रति इत्युक्ते लङ्काम् इति न, परन्तु तत्र जनस्थानम् इति एकं स्थानम् आसीत्। तत्र गत्वा शूर्पणखा किं करोति इति अद्य पश्यामः। रघुवंशस्य 12 सर्गस्य 42तमः श्लोकः। प्राप्य चाशुजनस्थानं खरादिभ्यस्तथाविधम् रामोपक्रममाचख्यौ रक्षः परिभवं नवम्। सरलः श्लोकः। शूर्पणखा तत्र जनस्थानं गच्छति। तत्र खरः इति रावणस्य एव बन्धुः निवसति स्म। एतं खरं सा रामेण यत्किमपि कृतं लक्ष्मणेन यत्किमपि कृतं तत्सर्वं वर्णयति इति अस्य श्लोकस्य आशयः अस्ति। प्राप्य च आशु जनस्थानं खरादिभ्यः तथाविधं राम उपक्रमम् आचख्यौ रक्षः परिभवं नवम्। किं क्रियापदम्? आचख्यौ, अकथयत्, न्यवेदयत्, अवदत्, उक्तवती इति अर्थः। आ उपसर्गपूर्वकः चक्षिङ् इति धातुः अस्ति। चक्षिङ् व्यक्तायां वाचि टु स्पीक् इति धातुः अदादिगणे वर्तते। अयं धातुः आत्मनेपदी अस्ति। चष्टे इति तस्य लट्लकारस्य प्रथमपुरुषैकवचनं भवति। परन्तु केषुचन लकारेषु अयं धातु उभयपदीरूपेण प्रयुज्यते। यथा लिट् लकारः, लुङ् लकारः, लृट् लकारः, इतोपि केचन लकाराः सन्ति। एतेषु लकारेषु अस्य धातोः परस्मैपदस्य अपि रूपाणि भवन्ति, आत्मनेपदस्य अपि रूपाणि भवन्ति। अनेनैव प्रकारेण अत्र लिट् लकारस्य परस्मैपदस्य रूपं प्रथमपुरुषैकवचनस्य रूपं प्रयुक्तमस्ति।
आचख्यौ चक्ष इति धातोः ख्या इति आदेशः भवति तत्र लिट् लकारस्य प्रथमपुरुषे एकवचनम् आचख्यौ उक्तवती इति आशयः। का आचख्यौ अत्र श्लोके कर्तृपदं न वर्तते परन्तु सन्दर्भेण सा शूर्पणखा इति अत्र अस्माभिः अवगन्तव्यम् अध्यारीयते इति आशयः। सो का आचख्यौ शूर्पणखा इति शेषः। अत्र कर्तृपदं न वर्तते सन्दर्भः अस्ति अतः शूर्पणखा इति ज्ञायते। शूर्पणखा किम् उक्तवती किम् आचख्यौ तत्र शब्दः कः अस्ति तथाविधम् exactly as happened. We have seen this word earlier also. So tatha vidha asya iti tatha vidham yatha ghatitam yena prakarena abhavat tat sarvam sarvam vrittantam yatha abhavat tatha शूर्पणखा उक्तवती इत्युक्ते स्वस्य नासिका कर्णः इत्येतयोः कर्तनम् अजायत इति सर्वं सा स्पष्टरूपेण उक्तवती इति आशयः। इतोपि शूर्पणखा किम् उक्तवती इति चेत् अत्र द्वितीयायां पङ्क्तौ अयं सर्वः विषयः वर्तते। रामोपक्रमम् आचख्यौ रक्षः परिभवं नवम्। रामोपक्रमं नवम रक्षः परिभवम्। New insult or a fresh insult made by Rama. रामोपक्रमं नवम रक्ष परिभवम्। रक्ष परिभवः इत्युक्ते रक्षसां परिभवः राक्षसानाम् अनादरः। परिभवः इति शब्दः अस्माभिः पूर्वमपि दृष्टः अस्ति। अनादरः इति अर्थः अयं राक्षसानाम् अनादरः अस्ति इति सा उक्तवती। कीदृशः अयं राक्षसानाम् अनादरः रामोपक्रमं रामेण प्रारब्धः तथा च नवः पूर्वम् एतादृशम् अस्माकं विषये अस्माकं सन्दर्भे केनापि न कृतम् अयं नूतनः अनादरः अस्ति इति अपि सा तत्र उक्तवती। रामोपक्रमम् अत्र रामस्य उपक्रमः इति समस्तपदस्य विग्रहः। अंडरस्टैंड दिस। कीदृशः परिभवः उत्तरं किं रामोपक्रमं परिभवः नपुंसकलिङ्गे अस्ति अयं शब्दः। रामोपक्रमम् इत्यस्य समासविग्रहः कः रामस्य उपक्रमः। उपक्रमः इति पुल्लिङ्गे वर्तते। रामेण यस्य प्रारम्भः कृतः तादृशः परिभवः। उपक्रमः इत्युक्ते प्रारम्भः उपक्रम्यते इति उपक्रमः। अत्र मया कः विशेषः उक्तः पुनरेकवारं वदामि। उपक्रम इज अ पुल्लिंग वर्ड परंतु तत्पुरुष समासस्य उत्तरपदरूपेण यदा सः प्रयुज्यते तदा समस्तपदं नपुंसकलिङ्गे प्रयुज्यते। अतः रामोपक्रमम् इति नपुंसकलिङ्गे परन्तु उपक्रमः इति पुल्लिङ्गः शब्दः। एतादृशः अयम् अनादरः रामोपक्रमम् अस्ति इत्युक्ते रामेण प्रारब्धः अस्ति किञ्चन नवम् अस्ति नूतनम् अस्ति। पूर्वम् एतादृशः अनादरः न केनापि कृतः इदं सर्वं रामेण नूतनरूपेण प्रारब्धम् इति अर्थः। अतः अयं रामेण प्रारब्धः राक्षसानां नूतनः परिभवः अस्ति इति शूर्पणखा अवदत् इति आशयः। कस्मै अवदत् खरादिभ्यः। अत्र शब्दः अस्ति खर एंड अदर्स। खरः दूषणः इत्यादिभ्यः राक्षसेभ्यः सा सर्वं वृत्तान्तम् अकथयत्। खर एंड दूषण आर स्टेप ब्रदर्स ऑफ रावण। रावणस्य द संस्कृत वर्ड इज विमातृज स्टेप ब्रदर। विमातृजौ इत्युक्ते अपरमातृसुतौ खरः तथा च दूषणः। They were staying in this particular area called Janasthana. So Shurpanakha went to the Janasthana and she told Khara and Dushana about this fresh insult that Rama has done. Kada achakhyau kada etat sarvam sa uktavati आशु जनस्थानं प्राप्य। आशु इत्युक्ते immediately विलंबं विना अचिरात् झटिति त्वरितं शीघ्रं। She did not waste any time. Immediately she went back. तत्र अचिरात् गत्वा प्राप्ति इत्युक्ते तत्र गत्वा जनस्थानम् इति तस्य स्थानस्य नाम
दण्डकारण्ये जन इत्याख्यं स्थानमस्ति यत्र खर दूषणः इत्यादयः राक्षसाः निवसन्ति स्म। तत्र झटिति गत्वा सा सर्वम् अपि वृत्तान्तं न्यवेदयत्, उक्तवती इति अस्य श्लोकस्य आशयः। यथा मया उक्तं श्लोकः सरलः अस्ति। आशु जनस्थानं प्राप्य खरादिभ्यः तथाविधं रामोपक्रमं नवम रक्ष परिभवम च आचख्यौ. As I mentioned, there is no kartrupada. You have to assume Shurpanakha achakhyau iti. Arthaha nasika karnachedanat anantaram avilambena Shurpanakha janasthanam gatva tatra vidyamanan kharadushanadin rakshasan sarvam vrittantam uktva ayam रामेण प्रारब्धः राक्षसानां नूतनः अनादरः अस्ति इति न्यवेदयत्. नि प्लस अवेदयत्, न्यवेदयत्. पुस्तके दत्तः अर्थः सा शूर्पणखा शीघ्रमेव रक्षसां निलयम् इत्युक्ते गृहं स्थानं, निलयं जनस्थानं प्राप्य तत्रत्येभ्यः खरप्रमुखेभ्यः राक्षसेभ्यः Swangavairuppyam, the virupata that she has obtained because the nose and the ear was cut. Swangavairuppyam apaditavantau Ramalakshmanau pratikartum udyuta. Apaditavantau, the creators of that vyanga, Ramalakshmanau pratikartum udyuta. Rakshasakulasya eva ayam paribhavaha iti uccaihi ghoshitavati iti pustake dattaha arthaha. रघुवंशस्य 12 सर्गस्य 43तमः श्लोकः। मुखावयवलूनां तां नैरृता यत्पुरोदधुः रामाभियायिनां तेषां तदेवाभूतमङ्गलम्। अत्र विशेषः कथाभागः न वर्तते। खरः दूषणः तथा च अन्येऽपि राक्षसाः शूर्पणखायाः वचनं श्रुत्वा रामेण सह योद्धुं तत्र गताः इत्येव आशयः। परन्तु अयमेव विषयः कालिदासेन येन प्रकारेण उपस्थापितः अस्ति सः बहु रोचकः वर्तते। पश्यामः। मुख अवयवलूनां तां नैरृताः यत् पुरः दधुः राम अभियायिनां तेषां तदेव अभूत अमंगलम्. What Kalidasa says over here is that after listening to this insult from Shurpanakha, Khara and Dushana told Shurpanakha to guide them to the place where Rama and Lakshmana are staying so that they can go there and take the revenge. So therefore, Khara, Dushana and the entire army led by Shurpanakha went to wherever Rama and Lakshmana were staying in the Panchavati. This entire process is described by Kalidasa, and Kalidasa says the fact that army is being led by a leader who itself does not have a nose and ear is itself such a big ashubha, such a big amangala, that this action itself guaranteed their loss. इति अत्र कालिदासेन आशयः स्पष्टीकृतः अस्ति। पश्यामः। अत्र वाक्यद्वयं वर्तते। प्रथमायां पङ्क्तौ प्रथमं वाक्यं, द्वितीयायां पङ्क्तौ अपरं वाक्यं। प्रथमायां पङ्क्तौ दधुः इति क्रियापदम्, अधारयन्, अस्थापयन् इति अर्थः। धारणपोषणयोः इति जुहोत्यादिगणस्य धातुः। लिट् लकारस्य प्रथमपुरुष बहुवचनं ते इत्युक्ते खर दूषणादयः राक्षसाः अस्थापयन् इति आशयः। के दधुः नैरृताः इति शब्दः अत्र प्रयुक्तः अस्ति। निर्वृतिः इत्युक्ते अमङ्गलं, निर्वृत्याः अपत्यं, नैरृतः इत्युक्ते राक्षसः। Very precise word used by Kalidasa. He is talking about an amangala that is happening. अत्र श्लोके अपि अन्तिमः शब्दः अमङ्गलम् इति अस्ति। अतः राक्षसाः इत्यस्य स्थाने नैरृताः इति विशेषः शब्दः कालिदासेन प्रयुक्तः अस्ति। So using precise words in precise places is also a pratibha. So nirrutihi इत्युक्ते अमङ्गलम्, अमङ्गलस्य यद् अपत्यं तस्य अमङ्गलमेव अभवत्
इति अत्र श्लोके आशयः अस्ति। अतः एते सर्वे नैरृताः, र प्लस रु, नैरृताः इत्युक्ते राक्षसाः, दधुः अस्थापयन्, कम अस्थापयन्, ताम इत्युक्ते शूर्पणखाम् अस्थापयन्। अस्थापयन् इत्युक्ते they made her leader. That's going to come in the same line ahead. So नैरृताः शूर्पणखां दधुः। इदानीं शूर्पणखायाः वर्णनं कथं कृतमस्ति? कीदृशी शूर्पणखा? मुखावयवलूना, यस्याः मुखस्य अवयवाः छिन्नाः जाताः, तादृशी इत्युक्ते मुख अवयवलूना, मुखस्य अवयवाः मुखावयवाः, लूना इत्युक्ते छिन्ना, मुखावयवाः लूनाः यस्याः सा इति मुखावयवलूना, सा शूर्पणखा यस्याः मुखस्य अवयवाः छिन्नाः जाताः, तां शूर्पणखां ते इत्युक्ते खरदूषणादयः राक्षसाः दधुः इत्युक्ते अस्थापयन्। कुत्र अस्थापयन्? पुरहा. There is a word over here, पुरहा, in front of that particular army. अग्रे इति आशयः। एते नैरृताः शूर्पणखाम् अग्रे अस्थापयन्। पुरस् इति अव्ययम्, अग्रे अग्रतः इति अर्थः। सर्वे राक्षसाः शूर्पणखाम् अग्रे धृतवन्तः। ते शूर्पणखाम् अग्रे कृत्वा रामेण सह युद्धं कर्तुं गताः इति आशयः। एषा क्रिया एव तेषाम् अमङ्गलस्य कारणम् अभवत् इति द्वितीयायाः पङ्क्तेः अर्थः। रामाभियायिनां तेषां तदेव अभूत अमंगलम. Tadeva means whatever they did just now by putting Shurpanakha in front and following her, Tadeva abhut amangalam. Abhut लुङ् लकारस्य रूपमस्ति, अभवत् जातम् इति आशयः। किम् अभवत्? अमङ्गलम्, न मङ्गलम् इति अमङ्गलम्, अशुभम् अभवत्। कस्य अशुभम् अभवत्? तेषाम् इत्युक्ते तेषां नैरृतानां राक्षसानां खरदूषणादीनाम् अमङ्गलम् अभवत्। तेषाम् इत्युक्ते कीदृशानां राक्षसानां? रामाभियायिनाम्। षष्ठी बहुवचनमस्ति, रामाभियायिन् इति प्रातिपदिकम्। कः अर्थः? रामम् अभियाति, रामस्य सम्मुखं, रामस्य निकटे रामेण सह योद्धुं गच्छति, सः रामम् अभियाति इत्युक्ते रामाभियायी अस्ति। रामाभियायिन् इति प्रातिपदिकं, तस्य षष्ठी बहुवचनं रामाभियायिनाम्। अभि उपसर्गपूर्वकः या इति धातुः ऋणिनि इति तत्र कृत् प्रत्ययः अस्ति। अभियायिन् इति प्रातिपदिकं सिद्ध्यति। रामस्य सम्मुखं गच्छतां राक्षसानाम् अमङ्गलम् अभवत् इति अर्थः। किम् अमङ्गलम् अभवत्? In answer to that question, you have to connect the entire first line. Kim amangalam abhavat? Yat. There is a yat word over here in the first line. Yat mukhavayavaloonam tam puraha dadhuhu tadeva. सर्वे राक्षसाः रामेण सह योद्धुं कर्णेन नासिकया च विच्छिन्नां शूर्पणखाम् अग्रे कृत्वा यदगच्छन् तदेव तेषाम् अमङ्गलम् अभूत्। यस्य अवयवाः भग्नाः सन्ति तस्य अग्रे सरणम् अशुभम् अस्ति इति अत्र आशयः। Very beautiful way of putting the entire situation in front of us. नैरृताः तां मुखावयवलूनां यत् पुरहा दधुः तदेव तेषां रामाभियायिनाम् अमङ्गलम् अभूत्। यस्याः मुखस्य अवयवाः छिन्नाः जाताः तादृशीं शूर्पणखाम् अग्रे कृत्वा यत् खरादयः राक्षसाः रामेण सह योद्धुम् अगच्छन् तदेव तेषाम् अमङ्गलम् आसीत्। पुस्तके दत्तः अर्थः, खरादयः राक्षसाः
छिन्नकर्णनासां शूर्पणखाम् अग्रे कृत्वा यतो रामम् अभिद्रुतवन्तः, अटैक्ट, अभिद्रुतवन्तः, तदेव तेषाम् अमङ्गलकरम् आसीत् इति आशयः। रघुवंशस्य 12 सर्गस्य 44तमः श्लोकः। उदायुधानापततस्तान् दृप्तान् प्रेक्ष्य राघवः निदधे विजयाशंसां चापे सीतां च लक्ष्मणे। पुनरेकवारं कथाभागः नास्ति। रामः तान् सर्वान् राक्षसान् दृष्ट्वा तैः सह युद्धं कर्तुं सज्जः जातः इत्येव आशयः, परन्तु अयमेव आशयः कालिदासेन यथा वर्णितः अस्ति बहु रुचिकरः अस्ति। पश्यामः। उदायुधान् आपततः तान् दृप्तान् प्रेक्ष्य राघवः निदधे विजयाशंसां चापे सीतां च लक्ष्मणे। किं क्रियापदं? निदधे। दधुः इति क्रियापदम् अस्माभिः पूर्वस्मिन् श्लोके दृष्टं। स्थापितवन्तः इति तस्य अर्थः आसीत्। सः एव अर्थः अत्रापि अस्ति। निदधे इत्युक्ते स्थापितवान्, निहितवान्, सो केप्ट इन द विसिनिटी इति अर्थः। नि उपसर्गपूर्वकः धा इति धातुः, तस्य लिट् लकारस्य प्रथमपुरुषैकवचनं निदधे। कः निदधे? राघवः, श्रीरामचन्द्रः। कम निदधे? This is very beautifully explained by Kalidasa. विजयाशंसां, विजयस्य आशां सः स्थापितवान्. He put his hope of winning. Understand this very carefully. विजयस्य आशंसा, विजयस्य आशा। विजयः इत्युक्ते जयः, युद्धे यशः प्राप्तिः। आशंसा इत्युक्ते आशा, इच्छा, आकांक्षा। So Rama kept his desire of winning. कुत्र निदधे? चापे निदधे। चापः इत्युक्ते धनुः, धनुष्य। रामः धनुषी विजयस्य इच्छां स्थापितवान्। In other words, विजयस्य इच्छया सः धनुः उत्थापितवान्. He kept his hopes of winning on the bow, means he lifted the bow with a hope, with a goal, with a desire of winning. See the way Kalidasa represents it. चापे विजयाशंसां निदधे। सः धनुषी स्वस्य विजयस्य इच्छां स्थापितवान्। इत्युक्ते विजयस्य इच्छया सः धनुः उत्थापितवान्। इतोपि किं निदधे? सीतां निदधे। He also kept सीता. रामः सीतामपि स्थापितवान्। रामः सीतां कुत्र निदधे? लक्ष्मणे निदधे। He gave the custody of Sita to Lakshmana, took the custody of his dhanush and went on the battle. रामः सीतायाः रक्षणार्थं तां लक्ष्मणस्य सकाशे स्थापितवान्। सीतायाः रक्षणार्थं सः लक्ष्मणं नियुक्तवान्। तथा च विजयस्य इच्छया सः धनुः उत्थापितवान्। राघवः विजयाशंसां चापे निदधे। राघवः सीतां लक्ष्मणे निदधे इति आशयः। The rest of the part, that is the first line, is almost trivial. Ramaha Sita Vijayashamsam च कदा निदधे? द्रुप्तान् प्रेक्ष्य। प्रेक्ष्य इत्युक्ते दृष्ट्वा। द्रुप्तान् इत्युक्ते गर्वान्वितान्। दृप्त गर्वान्वित, ते राक्षसाः सर्वे गर्वान्विताः आसन्। तान् दृष्ट्वा रामः चापे विजयाशंसां लक्ष्मणे सीतां च निदधे। कीदृशान् दृप्तान् प्रेक्ष्य? How are these rakshasas being described? तान् उदायुधान् आपततः। सर्वेपि शब्दाः द्वितीयायाः बहुवचने सन्ति। दृप्तान् इत्यस्य विशेषणरूपेण एते प्रयुक्ताः। तान्
उदायुधान आपततः. Essentially the first three words, उदायुधान आपततः तान. तान इत्युक्ते खरदूषणादीन् राक्षसान्. उदायुधान इत्युक्ते यैः हस्ते शस्त्रं धृतमस्ति, युद्धाय ये सज्जाः सन्ति, ते उदायुधाः. उद्यतम आयुधम यैः. उद्यतम लिफ्टेड अप और गृहीतम उच्चैः धृतम स्वीकृतम. आयुधम इत्युक्ते शस्त्रम. युद्धम येन क्रियते तत् आयुधम. शस्त्रम इति अर्थः. उद्यतम आयुधम इत्युक्ते गृहीतम शस्त्रम यैः ते उदायुधाः. कीदृशाः? आपततः. आपतन्ति इत्युक्ते आगच्छन्ति. शत्रन्तमस्ति. आगच्छन्ति ते आपततः. शस्त्रं हस्ते गृहीत्वा ये आगच्छन्तः सन्ति, ये दृष्टाः, तान् खरादीन् राक्षसान् दृष्ट्वा रामः विजयाशंसां चापे निदधे, सीतां लक्ष्मणे निदधे. सो गर्वान्विताः खरादयः. दृप्त इत्युक्ते गर्वान्वित. गर्वान्विताः खरादयः राक्षसाः हस्ते शस्त्रं गृहीत्वा आगच्छन्तः आसन्. तां दृष्ट्वा रामः सीतां विजयाशंसां च निदधे इति आशयः. अन्वयं पश्यामः. तान् उदायुधान् आपततः दृप्तान् प्रेक्ष्य राघवः सीतां लक्ष्मणे विजयाशंसां च चापे निदधे. हस्ते शस्त्रं सज्जीकृत्य वेगेन आगच्छतः तान् गर्वान्वितान् खरादीन् दृष्ट्वा रामः लक्ष्मणं सीतायाः रक्षणार्थं न्ययोजयत्. तथा च स्वयं विजयस्य आशया चापे शरं संस्थाप्य. So all this is reading between the lines. He kept his hope on the bow. Means what? He put arrow on the bow and got ready to fight. So विजयस्य आशया चापे शरं संस्थाप्य राक्षसैः सह युद्धं कर्तुं सज्जः जातः. पुस्तकस्थः अर्थः. युद्धाय आगतान् खरादीन् दृष्ट्वा रामः सीतारक्षणे लक्ष्मणं नियोज्य धनुर्धारी विजिगीषुः जेतुम् इच्छति इति विजिगीषुः तस्थौ इति पुस्तके दत्तः अर्थः. रघुवंशस्य 12 सर्गस्य 45तमः श्लोकः. भवतां चित्तुरपरीक्षायाः प्रश्नपत्रेषु वारं वारम् अयं श्लोकः दृश्यते. एको दाशरथिः कामं यातु धाना सहस्रशः, ते तु यावन्त एवाजौ तावांश्च ददृशे सतैः. In the battle, युद्धे रामः एकः एव आसीत्. एको दाशरथिः. राक्षसाः सहस्रशः आसन्. सहस्रशः यातु धानाः. परन्तु रामः यथा कौशलेन युद्धं कुर्वन् आसीत् यत् प्रत्येकं राक्षसः रामः मया सह एव युद्धं करोति इति अचिन्तयत्. So Rama was fighting so skillfully that almost 1,000 copies of Rama were present on the battlefield, all of them fighting simultaneously with all the Rakshasas. Iti tatra adrishyata. It appeared like that. Iti atra arthaha. Very beautiful idea. Ekaha dasharathihi kamam yatu dhanaha sahasrashaha te tu yavantaha eva ajau tavan cha ददृशे सतैः. पुनरेकवारं वाक्यद्वयम् अस्ति. प्रथमायां पंक्तौ एकं वाक्यं. तत्र वस्तुतः वर्णनम् अस्ति, वाक्यं नास्ति. युद्धे के के आसन् इत्यस्य तत्र प्रथमायां पंक्तौ वर्णनं वर्तते. दाशरथिः एकः, एको दाशरथिः, यातु धानाः कामं. कामम् इत्युक्ते यथेच्छम्, as many as you want. सहस्रशः. दाशरथिः, दशरथस्य अपत्यं पुमान् रामः एकः आसीत्. एकाकी आसीत्. He was alone.
यातुधानाः इत्युक्ते राक्षसाः, यातु इत्युक्ते अपि राक्षसः। सो यातु इति उकारान्त नपुंसकलिङ्गशब्दः, यातु यातुनि यातूनि राक्षसः इत्येव अर्थः। यातूनि दधाति, द वन हु प्रोटेक्ट्स द राक्षसास् इत्युक्ते राक्षससैनिकाः अन्येषां रक्षसां रक्षणं कुर्वन्ति इत्युक्ते राक्षसगणस्य सैनिकाः ते यातुधानाः। So they are also technically rakshasa, but they are the soldiers amongst the rakshasas. So yatudhanaha kamam yathecham yathepsitam सहस्रशः, सहस्रशः इति अव्ययम् अस्ति, तद्धित प्रत्ययान्तः शब्दः अयं, शस् इति प्रत्ययः तत्र विधीयते। असंख्यः, सहस्रशः does not mean thousand, सहस्रशः means thousands and thousands. So asanghyam, agonitam, as many as you want. So युद्धे रामः एकः एव आसीत्, राक्षसाः तु यथेच्छं सहस्रशः आसन् इति युद्धस्य वर्णनं कृतम् अस्ति। एतादृशे सति अपि किं ददृशे, ददृशे is कर्मणि लिट् लकार. So you have kartari 10 lakaras, lat, lot, ling and so on, and similarly you have karmani 10 lakaras. So karmani lat lakar, karmani lit lakar and so on. I have explicitly given how it will look in the kartari form and the karmani form. Understand this. Rakshasaha ramam dadrushuhu. Rakshasas saw the Ram. Iti kartari. कर्ता प्रथमायाम अस्ति, कर्मपदं द्वितीयायाम अस्ति, क्रियापदं कर्तृसदृशं तस्य रूपं भवति। कर्मणि प्रयोगे कथं भवति? राक्षसैः, सो कर्ता गोes in the tritiya, रामः, सो कर्मपदं comes in the prathama, and ददृशे, राक्षसैः रामः दृष्टः, राक्षसैः रामः अदृश्यत इति आशयः। अतः कैः ददृशे, so who is the karta? Taihi ityukte yatudhanaihi. There is the word taihi over here. Kaha dadrushe. So who is the karma? Saha, Ramaha. So saha taihi dadrushe Ramaha rakshasaihi dadrushe ityukte Ramaha rakshasaihi drishtaha iti arthaha. Putra dadrushe ajau. There is this hidden word over here. Eva ajau. Aji iti ikaranta strilinga shabdaha. Yuddham samarabhumihi rananganaha iti arthaha. Yuddhe ityukte samarabhumau ityukte ajau Ramaha drishtaha rakshasaihi. Kidrishaha dadrushe. Sottaihi saha ajau कीदृशः ददृशे. How did they see Rama? Everything else in the second line comes as an answer. Yavantah te tavan eva saha. So yavantah te, yat sankhyankaha te tavan eva saha, tat sankhyankaha Ramaha. As many as they were present, in the same quantity they saw Rama. यद्यपि रामः एकः एव आसीत्, तथापि सः इयता चापल्येन युद्धम् अकरोत् यत् प्रत्येकं राक्षसः रामः मया एव सह युद्धं कुर्वन् अस्ति इति अन्वभवत् इति अर्थः। तैः सह इत्युक्ते राक्षसैः रामः यावन्तः ते, as much as they were, तावान् एव ददृशे, in that quantity he was seen. अन्वयं पश्यामः। दाशरथिः एकः यातुधाना कामं सहस्रशः तैः आजौ तु ते यावन्तः तावान् सः इति ददृशे. The sentence construction is slightly convoluted. You can convert it into the kartari form. तैः इत्यस्य स्थाने ते इत्युक्ते राक्षसाः, आजौ तु ते यावन्तः तावान् सः इति अपश्यन् इति आशयः। युद्धे रामः एकाकी आसीत्,
राक्षसाः तु असंख्याकाः आसन् तथापि ते सर्वे स्वसंख्यकान् एव रामान् अपश्यन् रामः स्वकौशलेन एकस्मिन् एव समये प्रत्येकं सह युद्धम् अकरोत् इति आशयः। पुस्तके दत्तः अर्थः यद्यपि युद्धरङ्गे रामः एकाकी राक्षसाः तु सहस्रसंख्यकाः तथापि युद्धे प्रवृत्ते तैः युध्यन् रामः तावत् संख्याङ्कः एव दृष्टः यावत् संख्याङ्काः ते राक्षसाः आसन्। रामस्य युद्धकौशलं शस्त्रास्त्रप्रयोगनैपुण्यं च तथाविधम् इति भावः। रघुवंशस्य 12 सर्गस्य 46तमः श्लोकः। असज्जनेन काकुत्स्थः प्रयुक्तम् अथ दूषणम् न चक्षमे शुभाचारः स दूषणमिवात्मनः। पुनरेकवारम् अत्र कथाभागः नास्ति, केवलं युद्धस्य परिस्थितिः कालिदासेन वर्णिता अस्ति। सः दूषणः इत्याख्यः राक्षसः खरेण, खरः इति प्रमुखः आसीत्, खरेण दूषणः इत्याख्यः राक्षसः रामेण सह योद्धुं यः प्रेषितः आसीत् तं रामः न असहत। Rama did not take him lightly, Rama did not like him, Rama did not tolerate him, Rama did not appreciate the fact that he is attacking him and so on. इति एव अत्र कालिदासेन बहु सुन्दररूपेण वर्णितम् अस्ति। असज्जनेन काकुत्स्थः प्रयुक्तम् अथ दूषणं न चक्षमे शुभ आचारः सः दूषणम् इव आत्मनः। न चक्षमे इति क्रियापदम् इत्युक्ते चक्षमे इति मूलं क्रियापदं, न चक्षमे इति प्रयोगः क्रियते। सहनं न कृतवान् नैव असहत इति अर्थः। क्षम इति भ्वादिगणस्य धातुः, तस्य लिट् लकारस्य प्रथमपुरुषैकवचनं चक्षमे, तस्य निषेधः कृतः अस्ति। न चक्षमे, सहनं न कृतवान्। कः न चक्षमे? काकुत्स्थः इत्युक्ते रामः। We have already seen the derivation. काकुत्स्थस्य अपत्यं पुमान् इति काकुत्स्थः, सः रामः नैव असहत। किं न असहत, किं न चक्षमे? दूषणं, दूषण इत्याख्यं राक्षसम् इत्युक्ते खरसेनायाः यः सेनापतिः तं दूषणं रामः न असहत। कीदृशं दूषणं न असहत? See what Kalidasa says, असज्जनेन प्रयुक्तं दूषणं, राक्षससेनापतिना प्रेषितं दूषण इत्याख्यं राक्षसम्। असज्जन, असज्जन इत्युक्ते यः सज्जनः नास्ति, यः प्रशस्तः नास्ति, साधु नास्ति, राक्षसः इति अर्थः। सो असज्जन in general means दुर्जन, परन्तु अस्मिन् सन्दर्भे खरः इत्याख्यः राक्षसः असज्जनः इत्यनेन निर्दिश्यते। अनेन असज्जनेन प्रयुक्तः इत्युक्ते नियोजितः, प्रेषितः। खर इत्याख्येन असज्जनेन राक्षसेन रामेण सह योद्धुं दूषणः इत्याख्यः राक्षसः प्रेषितः आसीत्। तं दूषणाख्यं राक्षसं रामः न असहत. And on the next line, it's full of one very beautiful upama. Ramah katham na asahata. Shubhacharah asajjanena prayuktam atmanaha dushanam. Everything is there in the second line except for asajjanena, that gets overloaded and brought in the second line again. Shubhacharah ityukte satpurushaha. Shubha acharah yasya saha. शुभः इत्युक्ते शिवं, कुशलं, मङ्गलं, शुद्धः। आचारः इत्युक्ते आचरणम्। एतादृशः शुभाचारः इत्युक्ते सज्जनः मनुष्यः असज्जनेन प्रयुक्तम् आत्मनः दूषणम्। A सज्जन मनुष्य or a well behaved मनुष्य does not tolerate the insult made by a durjana. आत्मनः दूषणम्
इत्युक्ते आत्मनः दोषविधानम् asajjanena. So the word asajjana has to be repeated in the second line with a slightly different meaning. In the first line, asajjana means rakshas, khara, whereas in the second line, asajjana means durjana. अतः दुर्जनेन प्रयुक्तम इत्युक्ते उक्तम कथितम आत्मनः दूषणम दुर्जनेन स्वस्य विषये उक्ताः अनुचिताः शब्दाः स्वस्य विषये उक्ता भर्त्सना स्वस्य विषये उक्तः अपवादः अपवाद is not the व्याकरण अपवाद अपवादः अप is bad वाद is speaking अतः सज्जनः न सहते he does not tolerate that तथैव रामः दूषणम इत्याख्यम राक्षसम न असहत. So dushana word is used in two different places with two different meanings. One dushana is used to indicate the name of the rakshasa. Other dushana is used to indicate the meaning of dosha vidhanam, anuchitaha shabdaha and so on. Asajjana is a single word. It's used in both the places with more or less similar meaning. So this is not a shlesha or anything. Shlesha will require two completely different meanings. The word asajjana is used in a more or less similar meaning. Na sajjanaha asajjanaha. But just the interpretation is different. प्रथमायां पंक्तौ राक्षसः इति तस्य अर्थः स्वीक्रियते द्वितीयायां पंक्तौ दुर्जनः इति अर्थः स्वीक्रियते अतः दुर्जनेन स्वस्य कृतम् अपवादं शुभाचारः जनः लेशमपि यथा न सहते तथैव खरेण प्रेषितं दूषणाख्यं राक्षसं रामः न असहत इत्युक्ते रामः तस्य वधाय सज्जः जातः इति अत्र सर्वत्र आशयः. We'll see once again. So asajjanen prayuktam dushanam means the dushana rakshasa which was sent by the khara versus asajjanen prayuktam atmanaha dushanam, the insult made by a durjana. That insult is being linked to shubhachara. Sajjana manusha does not tolerate an insult. In the same way, Rama did not tolerate that rakshasa iti arthaha. Kutrachit keshuchana pustakeshu, the word shubhachara is also linked with kakustha. So they take the word shubhachara, I mean it will remain in the second pada. Shubhacharaha atmanaha dushanam na chakshame. It will still be there. But the word is also linked with the word kakustha. So just like asajjanena gets linked twice, once for the first line and once for the second line, in the same way, shubhacharaha iti shabdaha api kakusthaha shubhacharaha. So Rama had shubha acharanam. इत्यस्मिन् अर्थे अपि सः शब्दः उभयत्र अन्वेति केषुचन पुस्तकेषु युष्माकं पुस्तके अपि तादृशः अर्थः दत्तः वर्तते. अन्वयं पश्यामः. अथ सः काकुत्स्थः असज्जनेन प्रयुक्तं दूषणं शुभाचारः आत्मनः दूषणम् इव न चक्षमे. यथा शोभन आचारयुक्तः मनुष्यः स्वस्य भर्त्सनां नैव सहते तथैव ककुत्स्थवंशीयः रामः खरेण प्रेषितं दूषणं नैव असहत. पुस्तके दत्तः अर्थः रामः रक्षोभिः प्रेषितं दूषणाख्यम् असुरम् आत्मदूषणम् इव निग्रहीतुम् उद्युक्तः अभवत् इति आशयः.